Jai Sri Krishna. This video is for Gita Olympiad 2025. Om Shri Paramatmane Namaha. Shrimad-Bhagavad-Gita Athaikadashodhyayah. Arjuna Uvacha Madanugrahaya Paramam Guhyamadhyatma Sanyitam Yatvayoktam Vachastena Mohoyam Vigato Mama Bhavapyayau Hi Bhutanam Shrutau Vistarasho Maya तत्त्वकमलपत्राक्ष्यमाहात्म्यमपि चाव्ययम् एवमेतद्यथा तत्त्वमात्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपमैश्वरं पुरुषोत्तम मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्य मे पार्थरूपाणि शतशोधसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तथा बहून्यदृष्टपूर्वाणि पश्याश्चर्याणि भारत यहैकस्सं जगत्कृत्स्नं पश्याद्य सचराचरं मम देहे गुडाकेश यश्चान्यद्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम्. जय श्री कृष्ण.